ॐ श्रीकृष्णाय परमात्मने नमः। ॐ श्रीगुरुभ्यो नमः। अथ श्रीमन्नारायणीयम् अष्टनवतितमं दशकम् निष्कलब्रह्मोपासनावर्णनम्। यस्मिन्नेतद्विभातै यत इदमभवत् येन चेदय्ययेतद् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितय्यस्य भासा यो वाचान्दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। जन्माथो कर्मणाम स्फुटमिह गुणदोषादिकौ वान यस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारे बिभ्रच्छक्तिररूपोऽपि च बहुतररूपो वभात्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। नोतिर्यञ्जं न मार्त्यं न च सुरमसुरं न स्त्रियन्नो पुंसम् अद्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः शिष्टैर्यस्यान्निषेधे सति निगमशतैर्लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयम् भाति तस्मै नमस्ते। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियादैरपि सकलजगत् स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालपन्ति त्वामेकौ विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्मा भिदन्तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। सत्त्वेन सत्तया च खलु सदसत्त्वेन निर्वाच्यरूपा धत्तेया सावविद्या गुणफणिमतिवद् विश्वदृश्यावभासम् विद्या त्वं सैव याता श्रुतिवचनलवैर्यत्कृपास्यन्तलाभे संसारारण्यसद्यसृटनपरश्रुता मेति तस्मै नमस्ते। भूषासु स्वभावद्वा जगति घट शरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदनुनाप्यद्वितीयवपुस्ते स्वप्नद्रष्टुः प्रबोधे तिमिरलयविधौ जीर्णरञ्जोश्च यद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते।
यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलिनाहरन्तेऽनुकालम् येनैवारोपिताः प्राङ्निजपदमपि ते चावितारश्च पश्चात् तस्मै विश्वन्नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यम् त्रीशानामैक्यरूपं त्रिभिरपि निगमैर्गीयमानस्वरूपम् त्रिस्रोऽवस्था विदन्तं त्रियुगजननिजुषं त्रिक्रमाक्रान्तविश्वं त्रैलोकाले भेदहीनं त्रिभिरहमनिशैयोगभेदै भजे त्वाम् सत्यं शुद्धौ विबुद्धेञ्जयति तव वपुर्नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणा व्यञ्जनाधारभूतं निर्मूलं निर्मलं तं निरवधिमहिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्द सान्द्रप्रकाशम् दुर्वारं द्वादशारं त्रिशतपरिमिलत्षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमनुजगता चित्तसन्ध्यावमानम् चक्रन्ते कालरूपौ व्यथतयतु न मुथुमान् त्वत्पदैकावलम्बम् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयोगात् इति श्रीमन्नारायणीये निष्कलब्रह्मोपासनावर्णनं नाम अष्टनवतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ नवनवतितमं दशकम् वेदमन्त्रमूलात्मका विष्णुमहिमानुवर्णनम् विष्णोर्वीर्याणि को वा कथयतु धरणे कश्च रेणुन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि धत्ते प्रियमिह परमं धाम तस्याभियायाम् तद्भक्ता यत्र माद्यन्त्यमृतरसमरन्दस्य यत्र प्रवाहः आद्यायाशेषकर्त्रे प्रतिनिमिषनविनाय भद्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरात् दीनियज्ञार्चनादौ कृष्णाद्यञ्जन्मयो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतः पूर्णो यशोभिस्त्वरितमभिसरेत् प्राप्यमन्ते पदन्ते हे स्तोतारः कवीन्द्रास्तमिह खलु यथा चेतयध्वे तथैव व्यक्तौ वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः जानन्तश्चास्य नामान्यखिलसुखकरानीति सङ्कीर्तयध्वं हे विष्णो कीर्तनादेस्तव खलु महतस्तत्त्वबोधं भजेयम् विष्णोः कर्माणि सम्पश्यत मनसि सदा
यैः स धर्मान् बध्नात् यानीन्द्रस्यैष भृत्यः प्रियसख इव चौव्यात्तनोत्तक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशै यस्य सम्यक् प्रकाशम् विप्रेन्द्राजागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्महिन्मो वसानम् देवश्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तन्त्वां संस्तौमि नानाविधुननुतिवचनैरस्य लोकत्रयस्य व्यार्द्रौ बिभ्राजमाने विरचितवसतिं तत्र वैकुण्ठ लोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे दधुस्त्वां यत्र त्वय्येव जीवा जलशयन हरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभो ते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रै यत्किलाहुः कनकधरनि मृत्कर्णिकल्लोकरूपम् हे लोका विष्णुरेतद्भुवनमजनयत्तन्न जानीथ यूयम् युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपम् निहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीतैकतृप्ताश्चरथ मखपराहन्तनेच्छा मुकुन्दे मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वम् तत्प्रोक्तं यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादेष्वाविष्टोऽप्युद्गतात्वात् अमृतसुखरसञ्चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दधदपि च ततो निर्गतोऽनन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपि तावान् किमन् यत् स्तोकस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकमपुरीमकमम् भूयिष्ठं सान्द्रमोदात् त्वमकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमन् तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेवे स्फुटममृतरसाम्भोधिकल्लोलतुल्यम् सर्वोत्कृष्टामभीष्टां गुणरसेनैव चित्तं हरन्तीं मोतिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्णरोगात् इति श्रीमन्नारायणीये वेदमन्त्रमूलात्मका विष्णुमहिमानुवर्णनं नाम नवनवतितमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते अथ शततमं दशकं केशादिपादान्तवर्णनम्
अग्रे पश्यामि तेजो निबिडतरकलाय वलीलोभनीयम् पीयूषाप्लावितोऽहं तदनु तदुतरे दिव्यकैशोरवेशम् तारुण्यारम्भरम्यं परमसुखरसा स्वादरोमाञ्चिताङ्गैः आवीतन्नारदादेर्विलसदुपनिषत्सुन्दरी मण्डलैश्च नीलाभङ्कुञ्चिताग्रं घनममलतरं संयतञ्चारुभङ्ग्या रत्नोत्तंसाभिरामौ वलयितमुदयच्चन्द्रकैः पिञ्छजालैः मन्दारसङ्गृह्णीतं तव भृतकबरी भारमालोक्ययेऽहं स्निग्धश्वेतोर्ध्वपुण्ड्रामपि च सुललितां फालबालेन्दुवीतीम् हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितन् नेत्रयुग्मौ विभूते सान्द्रच्छायौ विशालारुणकमलदला पारमामुग्धतारम् कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मय्यनाथे उत्तुङ्गोल्लासिनासं हरिमणिमुकुरप्रोलसत्कण्डपाली व्यालोलत्कर्णपाशाञ्चित् तमकरण्मणिकुण्डलद्वन्द्वदीप्रम् उन्मीलद्दन्तपङ्क्तिस्फुरदरुणतरच्छाय बिम्बाधरान्तःप्रीते प्रस्यन्ति मन्दस्मितमधुरतरौ वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवालेनोपात्ता वेणुनालीं प्रसूतनखमयूखाङ्गिलीसङ्गशारां कृत्वा वक्त्रारविन्दे सुमधुरविकसद्राग मुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीतीम् उत्सर्पत्कौस्तुभश्रीततिभिररुणितं कोमलं कण्ठदेशं वक्षश्रीवत्सरम्यन् तरलतरसंवृद्धिप्रहारप्रतानं नानावर्णप्रसूनावलिकिसलयिनी वन्यमाला विलोलत् लोलम्बाल्लम्बमाना मुरसि तव तथा भावये रत्नमालाम् अङ्गे पञ्चाङ्गरागैरतिशयविकसत् सौरभाकृष्टलोकम् लीनानेकत्रिलोकी विततिमपि कृशां बिभ्रतं मध्यवल्लीं शक्राश्मन्यस्ततः प्रोज्ज्वलकनकनिभं पीतचेलन्दधानं ध्यायामोदितरश्मिस्फुटमणिरशना किङ्किणीमण्डितं त्वाम् ऊरुचारुतवोरुघनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभौ विशङ्क्य ध्रुवमणिषुमुखौ पीतचेलावृताङ्गौ आनम्राणां पुरस्तान्यसनधृतसमस्तार्थ
पालीसमुद्गतचायञ्जानुद्वयं च क्रमप्रतुलमनोज्ञे च जङ्घे निषेवे मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जत्प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नखरहिम करज्योत्स्नया चाश्रितानां सन्तापध्वान्तहन्त्रीं ततिमनुकलये मङ्गलामङ्गुलीनां योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजान्निवासः भक्तानां कामवर्षद्युतरु किल सलैनाथ ते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्णकारुण्यसिन्धो हृत्वा निःशेषतापान् प्रदिशतु परमानन्दसन्दोहलक्ष्मीम् अज्ञात्वा ते महत्त्वय्यदिह निगदितौ विश्वनाथ क्षमेताः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतल्लीलावतारैरिदमिह कुरुतामायुरो मा स्फीतल्लीलावतारैरिदमिह कुरुतामायुरारोग्यसौख्यम् इति श्रीमन्नारायणीयं समाप्तम् इति केशादिपादान्तवर्णनं नाम शततमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।